श्रीगणेशा शारदा गुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। यस्योद्धृतवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। एतत्त्रैलोक्यनिर्माणत्राणसंहारकारणं श्रीमत् श्रीरङ्गनाथस्य शासनं शाश्वतं वरम्। श्रीमत्श्रीरङ्गनाथाख्या श्रियस्त्रैलोक्यमङ्गलं परावरेश्वरधिरः चूडासञ्चारिशासनं रामानुजदयापात्रं ज्ञानवैराग्यभूषणं श्रीमद्वेङ्कटनाथार्यं वन्दे वेदान्तदेशिकम्। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् इतीन्द्रप्रवणं वन्दे रम्य जामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मत् आचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहितस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य यदैकसिन्धो रामानुजस्य चरणो शरणं प्रपद्ये। मातापिता युवतनय स्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम्। आद्यस्य न कुलपतेर्बहुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महाद्वहयपट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकार यतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। तत्त्वेन यचिद चिदीश्वर तुल्स्वभाव भोगापवर्गत्तदुपाय गरीरुदारः सन्दर्शयन्निरमिमीदपुराणरत्नं तस्मै नमो मुनिवराय पराशराय। श्रीरङ्गचन्दमसमिन्दिरयावहर्तुं विन्यस्य विश्वचिदजिन् नयनाधिकारम् यो निर्वहत्य अनिधिम् अङ्गुलिं मुद्रयैव सेनान्यमन्य विमुखास्तमश्रिम अशिश्रयामाम्। षडरिवो कलिजित्सरो भूतवेताళगोदा गुरून् मुनिवः कुलशेखरो भक्तपदरेणुभक्त्यर्णवो मधुरकविमतो यदीन्द्रं तदा अन्यानशेषन् गुरून् श्रियमभिवसुधां च नीलां च वैकुण्ठनाथं श्रीवत्सचिह्नमिश्रेभ्यो नम उक्तिमधीमहे यदुक्तयस्त्रयीकण्ठे यान्यमङ्गलसूत्रदाम्। रामानुजपद छाया गोविन्दाह्वानपायिनी तदा यट्टस्वरूपासा जीयन् मद्विश्रमस्थले। श्रीपराशरभट्टार्य श्रीरङ्गेशपुरोहितः श्रीवत्सङ्गसुतः श्रीमान् श्रेयसे मेस्तु भूयसे। पुराणमङ्गलश्लोक। नमस्तेस्तु वराहाय लीलयोद्धरदे महिं घुरमध्यागतो यस्य मेरु कणकणायते प्रलयोदन्वत् उत्तीर्णां प्रपद्येऽहं वसुन्धरां महावराहदंष्ट्राग्रा मल्लीकोश मधुव्रतां। श्रीवराहोवाच जागरेतु विशालाक्षी जानदो व्याप्य जानदं यो मे प्रगायते गेयं मम भक्त्या व्यवस्थितः यावन्दित्तच्छराण्यस्य गीयमाने यशस्विनी तावत् वर्षसहस्राणि स्वर्गलोके महीयते। रूपवान् गुणवान् शुद्धः सर्वधर्मभृतं वरः नित्यं पश्यति वै शक्तं वज्रहस्तं न संशयः मद्भक्तश्चाभिजायेत इन्द्रिणैकैकपदे स्थितः सर्वधर्मगुणश्रेष्ठः तत्रापि मम लुब्धः इन्द्रलोकात् परिभ्रष्टो मम गेयपरायणः
प्रमुक्तः सर्वसंसारैर्मम लोकं च गच्छति। एवं तु वचनं श्रुत्वा तत्प्रसादात् वसुन्धरा वराहरूपिणं देवं प्रत्युवाच शुभाननाम्। अहो गीतप्रभावो वै यस्त्वया परिकीर्तितः कश्च गीतप्रभावेन सिद्धिं प्राप्तो महातपाः। श्रीवराहुवाच शृणु तत्त्वेन ते देवी कथ्यमानं यशस्विनं यस्तु गीतप्रभावेन सिद्धिं प्राप्तो महातपाः। अस्ति दक्षिणद्भागे महेन्द्रो नाम पर्वतः तत्र क्षीरनदी पुण्या दक्षिणे सागरं गमां तत्र सिद्धाश्रमे भद्रे चण्डालाकृतनिश्चयः दूरात् जागरणे कादि मम भक्त्या व्यवस्थितः। एवं तु गायमानस्य गदा संवत्सरा दश स्वभागस्य गुणज्ञस्य मद्भक्तस्य वसुन्धरे कौमुदस्य तु मासस्य द्वादश्यां शुक्लपक्षके सुप्ते जने गदे यामे वीणामादाय निर्ययो ततो वर्मणि चण्डालो गृहीतो ब्रह्मरक्षसा अल्पप्राणा स्वभागो वै बलवान् ब्रह्मराक्षसः। दुःखेन सदुत्सन्दप्तो न च शक्तो विचेष्टितुम् उवाच वचनं मन्दं मादङ्गं ब्रह्मराक्षसम्। गच्छामि सन्तोषयितुम् अहं जागरणे हरिं गानेन पुण्डरीकाक्षं ब्रह्मराक्षसमुञ्जमाम्। एवमुक्ता स्वभागेन बलवान् ब्रह्मराक्षसः अमश्रवशमापन्नो न च किञ्चित् तमब्रवीत्। आत्मानं प्रतितावन्तं चण्डाला ब्रह्मराक्षसं किं त्वया चेष्टितव्यं मे एवं परितावसि। स्वभागवचनं श्रुत्वा ततो वै ब्रह्मराक्षसः उवाच वचनं घोरं मनुषाहारलोलुपः। अद्य मे दशरात्रं वै निराहारस्य गच्छतः धात्रा त्वं विहितो मह्यम् आहारपरितो मम। अद्य त्वां भक्षयिष्यामि वसामां सशोणिदम् तर्पयित्वा यथा न्यायं यस्यामि च यथेप्सितं। ब्रह्मरक्षो वचः श्रुत्वा स्वभागो गीतलारसः राक्षसं छन्दयामास मम भक्त्या व्यवस्थितः। शृणु दत्तं महाभागा भक्ष्योऽहं समुपागतः अवश्यमेतत्कर्तव्यं धात्रा दत्तं यथा तव। पश्चात् खादसि मां रक्षो जागरे विनिवर्तिते विष्णो सन्तोषणार्थाय मम एतत् व्रतमुत्तमं। रक्ष मां व्रतभङ्गाद्वि देवं नारायणं प्रति जागरे विनिवृत्तेदो मां भक्षय यथेप्सितम्। स्वभागस्य वचः श्रुत्वा ब्रह्मरक्षाक्षुदार्दितम् उवाच मधुरं वाक्यं स्वभागं तदनन्तरं। मोघं भाषसि चण्डाला पुरिरेषाम्यहं तुरी को हि रक्षो मुखाद् भ्रष्टः तन्मुखायाद्विवर्धते। बहवः सन्ति बन्धानो देशाशा बहवस्तदा आत्मदेशं परित्यज्य परेशं गन्तुमिच्छसि स्वशरीरविनाशाय न चागच्छति कश्चन रक्षसो मुखविभ्रष्टः पुनरागन्तुमिच्छसि। राक्षसस्य वचः श्रुत्वा चण्डालो धर्मसंस्थितम् उवाच मधुरं वाक्यं राक्षसं पिशिताशनं। यद्यप्यहं हि चण्डालः पूर्वकर्मविदूषितः प्राप्तोऽहं मानुषं भावं विदितेनान्तरात्मना। शृणु तत्समयं रक्षो येनागच्छाम्यहं पुनः दूरात् जागरणं कृत्वा लोकनाथस्य तृप्तये। सत्यमूलं जगत्सर्वं लोकः सत्ये प्रतिष्ठितः नाहं मिथ्या प्रवक्ष्यामि सत्यमेव वदाम्यहम्। अद्य मे समयस्तत्र ब्रह्मराक्षसतं शृणु शपामि सत्येन गदो यद्यहं न आगमे पुनः। यो गच्छेत् परदारंश्च काममोहप्रपीडितः तस्य पापेन लिप्येयं यद्यहं न आगमे पुनः। पाकभेदं तु यः कुर्यात् आत्मानश्चोपभुञ्जतः तस्य पापेन लिप्येयं यद्यहं न आगमे पुनः। दत्त्वा वै भूमिदानं तु
पुनराचिन्दति हयः तस्य पापेन लिप्येयं यद्यहं नागमे पुनः श्रियं भुक्तारूपवतीं पुनर्यस्तां विनिन्दति तस्य पापेन लिप्येयं यद्यहं नागमे पुनः यो अमावास्यं विशालाक्षी श्राद्धं कृत्वा श्रियं व्रजेत् तस्य पापेन लिप्येयं यद्यहं नागमे पुनः भुक्त्वा परस्य चान्नानि यस्तं निन्दिति निर्घृणः तस्य पापेन लिप्येयं यद्यहं नागमे पुनः यस्तु कन्यां ददामीति पुनस्तां न प्रयच्छति तस्य पापेन लिप्येयं यद्यहं नागमे पुनः षष्ठे अष्टम्योर अमावास्या चतुर्दश्योश्च नित्यशः स्नातानां गतिं गच्छे यद्यहं नागमे पुनः दस्यामीति प्रतिश्रुत्य न च यस्तप्रयच्छति गतिं तस्य प्रपद्ये वै यद्यहं नागमे पुनः मित्रभार्यां दुयो गच्छेत् कामबाणवशानुगः तस्य पापेन लिप्येयं यद्यहं नागमे पुनः गुरुपत्नीं राजपत्नीं येषु गच्छति मोहिताः तेषां गतिं प्रपद्ये वै यद्यहं नागमे पुनः यो वै दारद्वयं कृत्वा एकस्यां प्रीतिमान् भवेत् गतिं तस्य प्रपद्ये वै यद्यहं नागमे पुनः अनन्यशरणं भार्यां यौवने यः परित्यजेत् तस्य पापेन लिप्येयं यद्यहं नागमे पुनः गोकुलस्य तृषार्तस्य जलार्थमभिधावतः विघ्नमाचरते यस्तु तत्पापं स्यादनागमे ब्रह्मज्ञे च सुरापेचां चोरे भग्नव्रते तथा यागतिर्विहिता सद्भिः तत्पापं स्यादनागमे वासुदेवं परित्यज्य ये अन्यं देवम् उपासते तेषां गतिं प्रपद्ये वै यद्यहं नागमे पुनः नारायणमहान्यस्तु देवैः तुल्यं करोतिह तस्य पापेन लिप्येयं यद्यहं नागमे पुनः चण्डालवचनं श्रुत्वा परिस्तुष्टस्तु राक्षसः उवाच मधुरं वाक्यं गच्छ शीघ्रं नमोऽस्तु ते राक्षसेन विनिर्मुक्तः चण्डाला कृतनिश्चयः पुनर्गायति मह्यं वै मम भक्त्या व्यवस्थितः अध प्रभाते विमले विनिवृत्ते तु जागरे नमो नारायणेत्युक्त्वा स्वभागा पुनरागमात् गच्छतस्त्वरितं तस्य पुरुषः पुरतस्थितः उवाच मधुरं वाक्यं स्वभागं तदनन्तरं कुतो गच्छसि चण्डाला द्रुतं गमननिश्चितम् एतदाचक्ष्व तत्त्वेन यत्र ते वर्तते मनः तस्य तद्वचनं श्रुत्वा स्वभागा सत्यसम्मतः उवाच मधुरं वाक्यं पुरुषं तदनन्तरं समयो मे कृतो यत्र ब्रह्मराक्षससन्निधो तत्राहं गन्तुमिच्छामि यत्रासो ब्रह्मराक्षसः स्वभागवचनं श्रुत्वा पुरुषो भावशोधकः उवाच मधुरं वाक्यं स्वभागं तदनन्तरम् न तत्र गच्छ चण्डाला मार्गेणानेन सुव्रता तत्रासो राक्षसः पापा विशिताशी दुरासतः पुरुषस्य वचः श्रुत्वा स्वभागा सत्यसङ्गरः मरणं तत्र निश्चित्य मधुरं वाक्यमब्रवीत् न अहमेकं करिष्यामि यन्मां त्वं परिपृच्छसि अहं सत्ये प्रवृत्तो वै शीलं सत्ये प्रतिष्ठितम् ततश्च पद्मपत्राक्षा स्वभागं प्रत्युवाचः इत्येवं निश्चयस्तात् सुस्थितेस्तु गमिष्यतः ब्रह्मरक्षो अन्निगं प्राप्य सत्येशो कृतनिश्चयः उवाच मधुरं वाक्यं राक्षसं पिशिनाशनं भवदा समुज्ञातो गानं कृत्वा यदेप्सया विष्णुवे लोकनाथाय मम पूर्णो मनोरथः एतानि मम चाङ्गानि भक्षयस्व यथेच्छया स्वभागवचनं श्रुत्वा ब्रह्मरक्षो भयानकम् उवाच मधुरं वाक्यं स्वभागं संचितव्रतं
त्वमध्यरात्रो चण्डाला विष्णोर्जागरणं प्रति फलं गीतस्य मे देहि जीवितं यदि च इच्छसि ब्रह्मरक्षो वचः श्रुत्वा स्वभागा पुनरब्रवीत् यत्त्वया भाषितं पूर्वं मया सत्यं च यत्कृतं भक्षयस्व यथेच्छं मां दद्यां गीतफलं नदो चण्डालस्य वचः श्रुत्वा हेतुयुक्तम् अनन्तरम् उवाच मधुरं वाक्यं चण्डालं ब्रह्मराक्षसः अथ अथवा अर्धं तु मे देहि पुण्यं गीतस्य यद्फलं ततो मोक्ष्यामि कल्याण भक्षादस्माद् विभीषणात् ब्रह्मरक्षो वचः श्रुत्वा स्वभागा संशितव्रतः वाणीं कृष्णां समादाय ब्रह्मराक्षसमब्रवीत् भक्षयामीति संश्रुत्वा गीतमन्यत् किम् इच्छसि स्वभागस्य वचः श्रुत्वा ब्रह्मरक्षो भयावहम् उवाच मधुरं वाक्यं स्वभागं संचितव्रतम् एकयामस्य मे देहि पुण्यं गीतस्य यद्फलं ततो याससि कल्याण सङ्गमं पुत्रधारकैः श्रुत्वा राक्षसवाक्यानि चण्डालो गीतलालसः उवाच मधुरं वाक्यं राक्षसं कृतनिश्चयः नयामस्य फलं दद्यां ब्रह्मरक्षा स्तवेप्सितम् पिबस्व शोणितं मह्यं यत्त्वया पूर्वभाषितं स्वभागस्य वचः श्रुत्वा राक्षसापि सिदासनः सत्यवन्तं गुणज्ञश्च चण्डालमिदमब्रवीत् एकं गीतस्य मे देहि यत्त्वया विष्णुसंसदि निग्रहणात् तारयास्माद्वै तेन गीतफलेन माम् एवमुक्त्वा तु सा चण्डालम् राक्षसः शरणं गतः श्रुत्वा राक्षसवाक्यानि स्वभागा संचितव्रतः उवाच मधुरं वाक्यं राक्षसं पिशितासनं किं त्वया दुष्कृतं कर्म कृतं पूर्वं दुराक्षसः कर्मणो यस्य दोषेण राक्षसीं योनिमाश्रितः एवमुक्तस्वभागेन पूर्ववृत्तम् अनुस्मरन् राक्षसा शरणं गत्वा स्वभागमिदमब्रवीत् नाम्ना वै सोमशर्माहम् चरगो ब्रह्मयो निजः सूत्रमन्त्रपरिभ्रष्टो योगकर्मण्यधिष्ठितः तदोहं कार्ये यज्ञं लोभमोहप्रपीडितः यज्ञे प्रवर्तमानेदो शूलदोषस्त्वजायतः अध पञ्चमरात्रे तु असमाप्ते कृतावहम् अकृत्वा विमलं कर्म ततः पञ्चत्वमागतः तस्य यज्ञस्य दोषेण मातङ्गा शृणुयन्मम जातोऽस्मि राक्षसस्तत्र ब्राह्मणो ब्रह्मराक्षसः एवं तु यज्ञदोषेण वपुः प्राप्तम् इदं मम इत्युक्त्वा तु तदा रक्षः स्वभागं शरणं गतम् ब्रह्मरक्षो वचः श्रुत्वा स्वभागा संचितव्रतः बाणमित्यब्रवीत् वाक्यं ब्रह्मराक्षसचोदितः यन्मया पश्चिमं गीतं स्वरं कैशिकमुत्तमम् फलेन तस्य भद्रं ते मोक्षयिष्यामि किल्बिषात् वराहुवाच यस्तु गायति भक्त्या वै कैशिकं मम संसदि सत्तारयति दुर्गाणि स्वभागो राक्षसं यथा एवं तत्र वरं गुह्य राक्षसो ब्रह्म संस्थितः जातस्तु विमले वंशे मम लोकं च गच्छति स्वभागश्चापि शुश्रोणि मम चैवोपगायः कृत्वा तु विपुलं कर्म स ब्रह्मत्वमुपागतः एतद्गीतफलं देवी कौमुदद्वादशीं पुनः यस्तु गायति स श्रीमान् मम लोकं च गच्छति एतद्गीतफलं देवी कौमुदद्वादशीं पुनः यस्तु गायति स श्रीमान् मम लोकं च गच्छति इति श्रीकैशिकपुराणं सम्पूर्णम् सर्वं श्रीकृष्णार्पणमस्तु सर्वं श्रीकृष्णार्पणमस्तु सर्वं श्रीकृष्णार्पणमस्तु।